अथ शान्ति अध्यायः। हरिः ओम्। ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामं प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागुजः सहोजो मयि प्राणापानो जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु षण्णो भवतु भुवनस्य जस्पतिः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कयानश्चित्र आभुवदूति सदा व्रतः सखा कया सचिष्टया व्रताम् कस्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्दसः दृढाचिदारुजे वसु अविषूणः सखीनामविता चरितॄणां शतं भवास्योतिभिः कया त्वां न ऊत्यापि प्रमन्दसे व्रखन् कया श्रोत्रभ्य आभर इन्द्रो विश्वस्य राजति षण्णो अस्तु द्विपदे षण्चतुष्पदे षण्णो मित्रः शं वरुणः षण्णो भवत्वर्जमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः षण्णो वातः पवतागो षण्णस्तपतो सूर्यः षण्णः कनिकृतदेवः पर्जन्यो अभिवर्खतु अहानिशां भवन्तु नः शकुं रात्रिः प्रतिधीयतां षण्ण इन्द्राग्नि भवतां भोभिः षण्ण इन्द्रावरुणारातहव्या षण्ण इन्द्रापूषणा वाजसातौ समीन्द्रा सोमा सुविताय संयोः षण्णो देवीरविष्टय आपो भवन्तु पीतये संयुरविस्रवन्तु नः स्योना पृथिवीनो भवान् रक्षरा निवेशनि यच्छानः शर्म सप्रथाः आपो हिष्टामयो भुवस्थान ऊर्जे ददातन महीरणाय चक्षसे जो वः शिवतमोरसतस्य वाजयते हनः उशतीरिव मातरः तस्मा आरङ्गमामभो जसख्याय जिन्वत आपो जनयथा च नः द्युः शान्तिरान्तरिक्षकं शान्तिः पृथिवी शान्तिरापः शान्तिरो खदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वकं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिं द्रते द्रगं हमामित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्षामहे द्रते द्रगं हम योक्ते संद्रसि जिव्यासन् योक्ते संद्रसि जिव्यासं नमस्ते हरसे शोचिखे नमस्ते अस्पर्शिखे अन्यामस्ते अस्मत्पन्तु हेतयः पावको अस्मभ्यग्ं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्कनवे नमस्ते भगवन् नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रिया तस्मै सन्तु जोस्मान् द्वेष्टि च वयान् विक्मा
तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतकं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् इति शान्ति अध्यायः।